श्री ललिता अष्टोत्तर शतनामावली ॐ ऐं ह्रीं श्रीं रजताचरशृङ्गाग्रमध्यस्थायै नमः ॐ ऐं ह्रीं श्रीं हिमाचलमहावंशपावनायै नमः ॐ ऐं ह्रीं श्रीं शङ्करार्थाङ्गसौन्दर्यशरीराय नमः ॐ ऐं ह्रीं श्रीं लसन्मरकथस्वच्छविग्रहायै नमः ॐ ऐं ह्रीं श्रीं महातिशयसौन्दर्यलावण्यायै नमः ॐ ऐं ह्रीं श्रीं शशाङ्कशेखरप्राणवल्लभायै नमः ॐ ऐं ह्रीं श्रीं सदा पञ्चदशात्मैक्यस्वरूपायै नमः ॐ ऐं ह्रीं श्रीं वज्रमाणिक्यकटकिरीटायै नमः ॐ ऐं ह्रीं श्रीं कस्तूरीतिलकोल्लासनिटलायै नमः ॐ ऐं ह्रीं श्रीं भस्मरेकाङ्किततलसन्मत्तकायै नमः ॐ ऐं ह्रीं श्रीं विकचाम्भोरुहदलोचनायै नमः ॐ ऐं ह्रीं श्रीं शरच्चाम्पेयपुष्पाभनासिकायै नमः ॐ ऐं ह्रीं श्रीं लसत्काञ्चनताटङ्कयुगलायै नमः ॐ ऐं ह्रीं श्रीं मणिदर्पणसङ्काशकपोलायै नमः ॐ ऐं ह्रीं श्रीं ताम्बूलपूरितस्मेरवदनायै नमः ॐ ऐं ह्रीं श्रीं बीजरदनायै नमः ॐ ऐं ह्रीं श्रीं कम्बुपूगसमध्यायकन्धरायै नमः ॐ ऐं ह्रीं श्रीं स्थूलमुक्ताफलोदारसुहारायै नमः ॐ ऐं ह्रीं श्रीं गिरीशबद्धमाङ्गल्यमङ्गलायै नमः ॐ ऐं ह्रीं श्रीं पद्मपाशाङ्कुशलसत्कराब्जायै नमः ॐ ऐं ह्रीं श्रीं पद्मकैरवमन्दारसुमालिन्यै नमः ॐ ऐं ह्रीं श्रीं सुवर्णकुम्भयुग्माभस्सुकुचायै नमः ॐ ऐं ह्रीं श्रीं रमणीयचतुर्बाहुसंयुक्तायै नमः ॐ ऐं ह्रीं श्रीं कनकाङ्गदकेयुरभूषितायै kan नमः ॐ ऐं ह्रीं श्रीं बृहत्सौवर्णसौन्दर्यवसनायै नमः ॐ ऐं ह्रीं श्रीं बृहन्नितम्बविलसज्जघनायै नमः ॐ ऐं ह्रीं श्रीं सौभाग्यजातश्रृङ्गारमध्यमायै नमः ॐ ऐं ह्रीं श्रीं दिव्यभूषणसन्दोहरञ्जितायै नमः ॐ ऐं ह्रीं श्रीं पारिजातगुणाधिक्यपदाब्जायै नमः ॐ ऐं ह्रीं श्रीं सुपद्मरागसङ्काशचरणाय नमः ॐ ऐं ह्रीं श्रीं कामकोटिमहापद्मपीठस्थायै नमः ॐ ऐं ह्रीं श्रीं श्रीकण्ठनेत्रकुमुदचन्द्रिकायै नमः ॐ ऐं ह्रीं श्रीं सचामरमावाणीसव्यदक्षिणसेवितायै नमः ॐ ऐं ह्रीं श्रीं भक्तरक्षणदाक्षिण्यकटाक्षायै नमः ॐ ऐं ह्रीं श्रीं भूतेशालिङ्गनोद्भूतपुलकाङ्घ्यै नमः ॐ ऐं ह्रीं श्रीं अनङ्गजनकापाङ्गवीक्षणायै नमः ॐ ऐं ह्रीं श्रीं ब्रह्मोपेन्द्रशिरोरत्नरञ्जितायै नमः ॐ ऐं ह्रीं श्रीं शचीमुख्यामरवधूसेवितायै नमः ॐ ऐं ह्रीं श्रीं लीलाकल्पितब्रह्माण्डमण्डलायै नमः ॐ ऐं ह्रीं श्रीं अमृतादिमहाशक्तिसंवृत्तायै नमः ॐ ऐं ह्रीं श्रीं एकातपत्रसाम्राज्यदायिकायै नमः ॐ ऐं ह्रीं श्रीं सनकादिसमाराध्यपादुकायै नमः ॐ ऐं ह्रीं श्रीं देवर्षिभिस्तूयमानवैभवायै नमः ॐ ऐं ह्रीं श्रीं कलशोद्भवदूर्वासपूजितायै नमः ॐ ऐं ह्रीं श्रीं मत्तेभवक्त्रषड्वक्त्रवत्सलायै नमः ॐ ऐं ह्रीं श्रीं चक्रराजमहायन्त्रमध्यवर्त्यै नमः ॐ ऐं ह्रीं श्रीं चिदग्निकुण्डसम्भूतसुदेहायै नमः ॐ ऐं ह्रीं श्रीं शशाङ्कखण्डसंयुक्तमकुटायै नमः ॐ ऐं ह्रीं श्रीं मत्तहंसवधूमन्दगमनाय नमः ॐ ऐं ह्रीं श्रीं वन्दारुजनसन्दोहवन्दितायै नमः ॐ ऐं ह्रीं श्रीं अन्तर्मुखजनानन्दसंयुक्तायै नमः ॐ ऐं ह्रीं श्रीं पतिव्रताङ्गनाभीष्टफलदायै नमः ॐ ऐं ह्रीं श्रीं अव्याजकरुणापूरपूरितायै नमः ॐ ऐं ह्रीं श्रीं नितान्तसच्चिदानन्दसंयुक्तायै नमः ॐ ऐं ह्रीं श्रीं सहस्रसूर्यसंयुक्तप्रकाशायै नमः ॐ ऐं ह्रीं श्रीं रत्नचिन्तामणिगृहमध्यस्थायै नमः ॐ ऐं ह्रीं श्रीं हानिवृद्धिगुणाधिक्यरहितायै नमः ॐ हा। ऐं ह्रीं श्रीं महापद्मातवीमध्यनिवासायै नमः ॐ ऐं ह्रीं श्रीं जाग्रत्स्वप्नसुषुप्तीनां साक्षिभूत्यै नमः ॐ ऐं ह्रीं श्रीं महापापौघपापारां विनाशिन्यै नमः ॐ ऐं ह्रीं श्रीं दुष्टभीतिमहाभीतिभञ्जनायै नमः ॐ ऐं ह्रीं श्रीं समस्तदेवदनुजप्रेरकायै नमः ॐ ऐं ह्रीं श्रीं समस्तहृदयां भोजनिलयायै नमः ॐ ऐं ह्रीं श्रीं अनाहतमहापद्ममन्दिरायै नमः ॐ ऐं ह्रीं श्रीं सहस्रारसरोजातवासितायै नमः ॐ ऐं ह्रीं श्रीं पुनरावृत्तिरहितपुरस्थायै नमः ॐ ऐं ह्रीं श्रीं सावित्री सावित्रीसन्नुतायै नमः ॐ ऐं ह्रीं श्रीं लोपामुद्रार्चितश्रीमच्चरणाय नमः ॐ ऐं ह्रीं श्रीं सहस्ररतिसौन्दर्यशरीरायै नमः ॐ ऐं ह्रीं श्रीं भावनामात्रसन्तुष्टहृदयायै नमः ॐ ऐं ह्रीं श्रीं सत्यसम्पूर्णविज्ञानसिद्धिदायै नमः ॐ ऐं ह्रीं श्रीं श्रीलोचनकृतोल्लासफलगायै नमः ॐ ऐं ह्रीं श्रीं श्रीसुदाब्धिमणिद्वीपमध्यगायै नमः ॐ ऐं ह्रीं श्रीं दक्षाध्वरविनिर्भेदसाधनायै नमः ॐ ऐं ह्रीं श्रीं श्रीनाथसोदरीभूतशोभितायै नमः ॐ ऐं ह्रीं श्रीं चन्द्रशेखरभक्तात्तिभञ्जनायै नमः ॐ ऐं ह्रीं श्रीं सर्वोपाधिविनिर्मुक्तचैतन्यायै नमः ॐ ऐं ह्रीं श्रीं नामपारायणाभीष्टफलदायै नमः ॐ ऐं ह्रीं श्रीं सृष्टिस्थितितिरोधानसङ्कल्पायै नमः ॐ ऐं ह्रीं श्रीं श्रीषोडसाक्षरीमन्त्रमध्यगायै नमः ॐ ऐं ह्रीं श्रीं अनाद्यन्तस्वयंभूतदिव्यमूत्यै नमः ॐ ऐं ह्रीं श्रीं भक्तहंसपरीमुख्यवियोगायै नमः ॐ ऐं ह्रीं श्रीं मातृमण्डलसंयुक्तलितायै नमः ऐं ह्रीं श्रीं भण्डदैत्यमहासत्त्वनाशनाय नमः ॐ ऐं ह्रीं श्रीं क्रूरभण्डशिरच्छेदनिपुणाय नमः ॐ ऐं ह्रीं श्रीं धात्रच्युतसुराधीशसुखदायै नमः ॐ ऐं ह्रीं श्रीं चण्डमुण्डनिशुम्भादिखण्डनायै नमः ॐ ऐं ह्रीं श्रीं रक्ताक्षरक्तजिह्वादिशिक्षणायै नमः ॐ ऐं ह्रीं श्रीं महिषासुरदोर्वीर्यनिग्रहायै नमः ॐ ऐं ह्रीं श्रीं अभ्रकेशमहोत्साहकारणायै नमः ॐ ऐं ह्रीं श्रीं महेशयुक्तनटनतत्परायै नमः ॐ ऐं ह्रीं श्रीं निजभद्रुमुखाम्बोजचिन्तनायै नमः ॐ ऐं ह्रीं श्रीं वृषभध्वजविज्ञानभावनायै नमः ॐ ऐं ह्रीं श्रीं जन्ममृत्युजरारोगभञ्जनायै नमः ॐ ऐं ह्रीं श्रीं विधेयमुक्तविज्ञानसिद्धिदायै नमः ॐ ऐं ह्रीं श्रीं कामक्रोधादिषड्वर्गनाशनाय नमः ॐ ऐं ह्रीं श्रीं राजराजार्चितपदसरोजायै नमः ॐ ऐं ह्रीं श्रीं सर्ववेदान्तसंसिद्धसुतत्त्वाय नमः ॐ ऐं ह्रीं श्रीं श्रीवीरभक्तविज्ञाननिधानायै नमः ॐ ऐं ह्रीं श्रीं अशेषदुष्टदनुजसूदनाय नमः ॐ ऐं ह्रीं श्रीं सदा पञ्चदशात्मैक्यस्वरूपायै नमः ॐ ऐं ह्रीं श्रीं साक्षात् श्रीदक्षिणामूर्तिमनोज्ञायै नमः ॐ ऐं ह्रीं श्रीं हयमेधाग्रसम्पूज्यमहिम्ने नमः ॐ ऐं ह्रीं श्रीं दक्षप्रजापतिसुतवेषाढ्याय नमः ॐ ऐं ह्रीं श्रीं सुमबाणेक्षुकोदन्नपण्डितायै नमः ॐ ऐं ह्रीं श्रीं नित्ययौवनमाङ्गल्यमङ्गलायै नमः ॐ ऐं ह्रीं श्रीं महादेवसमायुक्तशरीरायै नमः ॐ ऐं ह्रीं श्रीं महादेवरतोत्सुकमहादेव्यै नमः महा। श्रीललिता अष्टोत्तरशतनामावली